Hari Om Namaste. Let us chant Srimad Bhagavad Gita, second chapter, Sankhya Yoga, Shlokas 27 and 28. Jatasya hi dhruvo mrityuhu dhruvam janma mritasya cha tasmad pariharyerthe natvam shochitu marhasi avyktadini bhutani व्यक्तमध्यानि भारत अव्यक्त निधनान्येव तत्र का परिदेवना जातस्य हि ध्रुवो मृत्युः जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च ध्रुवं जन्म मृतस्य च तस्मादपरिहार्येऽर्थे नत्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना हरिः ओम्।